इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। भारतीयान्तरिक्षयात्री शुभांशु शुक्ला एक्सियोम 4 इति अभियानस्य चालकदलस्य अन्ये त्रयः सदस्याः अन्ताराष्ट्रिय अन्तरिक्षस्थात्रात् स्वकीयस्य 18 दिवसानाम् ऐतिहासिकाभियानस्यानन्तरं सुरक्षितरूपेण पृथिवीं प्रत्यागतवन्तः। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् शांघाई सहयोगसंघटनेन आतंकवादस्य, पृथक्तावादस्य, उग्रवादस्य च विषयेषु सन्धिरहिता स्थितिः स्वीकरणीया। राष्ट्रपति द्रौपदी मुर्मुवर्या अवदत् यत् 47-द्विसहस्रतमवर्षपर्यन्तं विकसितराष्ट्रस्य लक्ष्यं प्राप्तुं राष्ट्रनिर्माणे शिक्षायाः महती भूमिका भविष्यति। अपि च भारतस्य आर वैशाली, हरिकाद्रोणावल्ली, कोनरू हम्पी, दिव्यादेशमुखश्च श्वः बटुनी इत्यत्र चतुरङ्गक्रीडायाः FIDE महिला विश्वचषकस्य चतुर्थे क्रीडाद्वन्द्वे क्रीडिष्यन्ति। अथ वार्ताः विस्तरेण। भारतीयान्तरिक्षयात्री शुभांशु शुक्ला एक्सियोम 4 इति अभियानस्य चालकदलस्य अन्ये त्रयः सदस्याः अन्ताराष्ट्रिय अन्तरिक्षस्थात्रात् स्वकीयस्य 18 दिवसानाम् ऐतिहासिकाभियानस्यानन्तरं सुरक्षितरूपेण पृथिवीं प्रत्यागतवन्तः सन्ति। स्पेस एक्स ड्रैगन इत्यन्तरिक्षयानं यत् ग्रेस इति नाम्ना विख्यातं तदद्य अपराह्ने कैलिफोर्नियायां सैन डिएगो इत्यस्य तटे प्रशान्तमहासागरे अवरोहितम्। चालकदलम् अधुना पृथिव्याः गुरुत्वाकर्षणं समायोजितं कर्तुं 7 दिवसानां पुनर्वासकार्यक्रमे भागं ग्रहीष्यति। दलनायकः शुक्लावर्यः अन्ताराष्ट्रिय अन्तरिक्षस्थात्रस्य यात्रां कुर्वाणः प्रथमभारतीयः, अपि च दलनायकस्य राकेश शर्मणः अनन्तरं द्वितीयः भारतीयान्तरिक्षयात्री वर्तते, यः 84-1900तमाब्दे अन्तरिक्षम् अगच्छत्। अन्ताराष्ट्रिय अन्तरिक्षस्थात्रे स्वकीयस्य प्रवासावधौ श्रीशुक्लावर्यः भारतसम्बद्धान् 7 विशिष्टान् सूक्ष्मगुरुत्वाकर्षणप्रयोगान् अकरोत्। एते प्रयोगाः भविष्यत्कालीनस्य ग्रहाणाम् अभियानाय, दीर्घावधिसम्बद्धाय अन्तरिक्षनिवासाय महत्त्वपूर्णसूचनाः समुपलब्धं कारयितुं कृताः सन्ति। रविवासरे नासायाः अभियानदलेन एक्सियोम 4 इत्यस्य चालकदलाय एकस्य पारम्परिकसमारोहस्य आयोजनं कृतमस्ति। समारोहे कथयन् श्रीशुक्लावर्यः स्वकीयान्तरिक्षयात्रां वास्तविकरूपेण अविश्वसनीयम् अकथयत्। आकाशगंगा नामकम् अभियानमिदं एक्सियोम स्पेस, अमेरिकायाः अन्तरिक्षसंस्थान नासा, भारतीयान्तरिक्षानुसन्धानसङ्घटनम् इति एतेषां मध्ये एकः सहयोगी प्रयासः वर्तते। प्रधानमन्त्री नरेन्द्र मोदी अन्तरिक्षे ऐतिहासिकाभियानात् पृथिवीं प्रत्यागतस्य दलनायकस्य शुक्लावर्यस्य स्वागतसत्कारं कर्तुं राष्ट्रेण सह सम्मिलितः अभवत्। प्रधानमन्त्रिणा सार्वजनिकसन्देशपटले भारतीय अन्तरिक्षयात्रिणः सुरक्षितप्रत्यावर्तनस्य प्रशंसा कृतास्ति। श्रीमोदीवर्यः प्रोक्तवान् यत् अन्ताराष्ट्रिय अन्तरिक्षस्थात्रस्य यात्रां कुर्वता प्रथमभारतीयान्तरिक्षयात्रिणः रूपेण दलनायकेन शुक्लवर्येण स्वकीयसमर्पणेन, साहसेन, अग्रणीभावनया च एकार्बुदस्वप्नान् प्रेरितम् अकरोत्। सः प्रोक्तवान् यत् एषा यात्रा देशस्य मानवान्तरिक्षयात्राभियानस्य गगनयान इत्यस्य उपलब्धिं प्रति गन्तुं सफलप्रयासः अस्ति। केन्द्रीय विज्ञान प्रौद्योगिकी मन्त्री डॉक्टर जितेन्द्र सिंहः अस्मिन् अवसरे भारतीय वायुसेनासमूहस्य दलनायकाय शुभांशुवर्याय एक्सियोम 4 इति अभियानस्य दलाय च वर्धापनम् अयच्छत्। वार्ताहरैः सह संवादं कुर्वन् डॉक्टर सिंहः प्रोक्तवान् यत् भारतेन अद्य अन्तरिक्षे वास्तविकरूपेण एकं स्थायिस्थानम् अधिगतम् अस्ति। सः प्रोक्तवान् यत् भारताय एतत् गौरवास्पदं क्षणमस्ति, यतो हि तस्य प्रतिभासम्पन्नानां पुत्राणाम् एकः सफलयात्रातः प्रत्यागच्छत्। मन्त्रिवर्यः प्रोक्तवान् यत् सर्वे अन्तरिक्षयात्रिणः सप्ताहेकं यावत् पुनर्वासकार्यक्रमे स्थास्यन्ति। सः प्रोक्तवान् यत् एक्सियोम 4, नासा, स्पेस एक्स इति एतेषां प्रतिनिधिभिः सह पृथग् रूपेण चर्चां विधास्यति। श्रीसिंहः अकथयत् यत् शुभांशु शुक्ला अगस्त मासस्य 17 दिनाङ्कं यावत् भारतम् आगमिष्यन्ति इति अनुमानमस्ति। राष्ट्रपति द्रौपदी मुर्मुवर्या शुभांशुवर्याय, अन्येभ्यः चालकदलस्य सदस्येभ्यः च कुशलप्रत्यागमनाय वर्धापनम् अयच्छत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन AIR मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बीजिंग नगरे शंघाई सहयोग संघटनस्य सदस्यैः सह चीनदेशस्य राष्ट्रपति शी जिनपिंग इत्यनेन सहापि मिलितवान्। एकस्मिन् सामाजिक पटलसन्देशे डॉक्टर जयशंकरः अवदत् यत् सः चीनस्य राष्ट्रपतिं भारत-चीनदेशयोः द्विपक्षीयसम्बन्धेषु अद्यतनस्थितीनां विषये अकथयत्। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् शांघाई सहयोग संघटनेन आतंकवादस्य, पृथक्तावादस्य, उग्रवादस्य च विषयेषु सन्धिरहिता स्थितिः स्वीकरणीया। डॉक्टर जयशंकरः अद्य सायंकाले चीनदेशस्य टियानजिन नगरे शंघाई सहयोग संघटनम् इत्यस्य विदेशमन्त्रिणाम् उपवेशने भागम् अभजत्। पहलगाम नगरे आतङ्क्याक्रमणस्य उल्लेखं कुर्वन् मन्त्रिवर्यः अवदत् यत् धार्मिकविभाजनं विधातुं जम्मूकश्मीरराज्यस्य पर्यटन अर्थव्यवस्थां दुर्बलं च कर्तुम् एतत् कुकृत्यं विहितमस्ति। सः अवदत् यत् संयुक्तराष्ट्रसङ्घस्य सुरक्षापरिषत् घटनायाः निन्दाम् अकरोत्। सहैव एतादृशस्य आतङ्कवादस्य अपराधीनाम् आयोजकानां, वित्तदातॄणां, प्रायोजकानां च उत्तरदायित्वं रेखाङ्कितम् अकरोत्। अन्ताराष्ट्रिय व्यवस्थायां वर्तमान अव्यवस्थायां प्रकाशयन् डॉक्टर जयशंकरः अवदत् यत् आर्थिक अस्थिरता वर्धमाना अस्ति। सः अवदत् यत् भारतं शांघाई सहयोग संघटनं मध्ये स्टार्टअप्स, नवोन्मेष, पारंपरिक औषध, सार्वजनिक आधारित संरचना पर्यन्तान् अनेकान् उपक्रमान् अकरोत्। सः अकथयत् यत् शांघाई सहयोग संघटनस्य सदस्यदेशानां मध्ये सहयोगं प्रगाढं कर्तुम् अधिकव्यापारस्य, निवेशस्य, विनिमयस्य च आवश्यकता वर्तते। राष्ट्रपतिः द्रौपदी मुर्मुवर्या अद्य प्रोक्तवती यत् भारतस्य राष्ट्रियं लक्ष्यं वैश्विकमहाशक्तिः भवितुं वर्तते। सा अवदत् यत् भारतेन आधारभूतसंरचना, स्वास्थ्यसेवा, अंतरिक्षविज्ञान प्रौद्योगिकी, कृत्रिमबुद्धि चेत्यादिषु अनेकेषु क्षेत्रेषु सुदीर्घयात्रा कृता अस्ति। सा अवदत् यत् 47-2000तमवर्षपर्यन्तं विकसितराष्ट्रस्य लक्ष्यं प्राप्तुं राष्ट्रनिर्माणे, भारतस्य भविष्यस्य स्वरूपनिर्माणे च शिक्षायाः महती भूमिका अवश्यमेव भविष्यति। अद्य अपराह्णे कटकनगरे रेवेन शॉ विश्वविद्यालयस्य 13तमे वार्षिकदीक्षान्तसमारोहे प्रवदन्ती राष्ट्रपति मुर्मुवर्या प्रसन्नतां प्रकटितवती यत् अधिकांशविभागेषु बालिकाः शीर्षस्थानं प्राप्तवत्यः। I am told that this year girl students have topped in 21 out of 27 departments. Over the last 5 years, girl students have consistently outperformed boys in academics. At the postgraduate level, the number of girl students who topped was more than 3.5 times that of the boys. This reflects India's shift from women empowerment to women-led development. The university has also seen a steady increase in enrollment from students in tribal areas, underprivileged groups and Divyangjan. इतः पूर्वं श्वः आरभ्य स्वस्य गृहराज्यस्य ओडिशायाः द्विदिवसीयायां यात्रायां राष्ट्रपतिवर्या कटकनगरस्य रेवेन शॉ बालिका उच्च विद्यालयस्य 3 भवनानां पुनर्विकासस्यापि आधारशिलाम् अस्थापयत्। सा अद्य अपराह्णे कटकनगरे 15 शताब्दौ प्रादुर्भूतस्य महान् ओडिया कवेः विदुषः च आदिकवि सरलादास इत्यस्य जन्मजयन्ती समारोहे भागम् अभजत्। तथा च 24-2000तमवर्षस्य कलिङ्गरत्नपुरस्कारं केन्द्रीयमन्त्रिणे धर्मेन्द्रप्रधानाय प्रायच्छत्। भारत ऋतुविज्ञानविभागेन अद्य राजस्थानस्य, जम्मूकश्मीरस्य च एकान्तस्थानेषु अतीव प्रचण्डवृष्टिः भविष्यति इति पूर्वानुमानं व्यक्तीकृतमस्ति। विभागस्यानुसारं बिहार, झारखण्ड, ओडिशा राज्येषु अपि आगामि दिनद्वये प्रचण्डवृष्टिः भविष्यति। आकाशवाण्या सह विशिष्ट संवादे ऋतुविभागस्य वरिष्ठः वैज्ञानिकः डॉक्टर आर.के. जेनामणि अवदत् यत् एतेषां राज्याणां कृते ऑरेंज अलर्ट इति नारङ्गवर्णीय सञ्चेतना प्रसारिता अस्ति। भारतस्य आर. वैशाली, हरिका द्रोणावल्ली, कोनरू हम्पी, दिव्या देशमुखश्च श्वः बटुनी इत्यत्र चतुरङ्गक्रीडायाः FIDE महिला विश्वचषकस्य चतुर्थे क्रीडाद्वन्द्वे क्रीडिष्यन्ति इति वार्ताः।